ज्ञानम् इति क्षेत्रम् तदा ज्ञानम् येयम् शोकम् समासता मद्भक्ता एतद्विज्ञाया मद्भावायोपपद्यते प्रकृतिम् पुरुषम् चैव विज्ञानानि उभावसि विकारम् च गुणा चैव विद्धि प्रकृतिसम्भवा कार्यकारणकर्तृत्वे हेतो प्रकृतिरुच्यते पुरुष सुख दुःखानां भोगत्वे हेतुरुच्यते प्रकृतिस्थो हि बुद्धे प्रकृतिमानान् कारणम् गुणसंयोस्य सदसंयोगिनसु उपद्रष्टानुमन्ता च भक्ता भोक्ता महेश्वर परमात्मेति चाकृतो एवं वेति पुरुषम् प्रकृतिम् च गुणे सह सर्वदा वर्तमानोऽपि हलो राम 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 अन्ये साङ्ख्ये